मङ्गलं शिव विश्वेश्वपालाय मङ्गलम् विश्वेशजाताय विश्वादिबीजाय श्रीविश्वेशजाताय विश्वादिबीजाय श्रीविश्ववन्द्याय मङ्गलं शिव विश्वेशपालाय मङ्गलम् चरबृन्दावन्द्याय मङ्गलं वरचरनीतिबोधाय मङ्गलम् गुरुरूपाधाराय गुरुराजराजाय गुरुरूपाधाराय गुरुराजराजाय परिभूतदेवाय मङ्गलं शिव विश्वेशपालाय मङ्गलं शिव विश्वेशपालाय मङ्गलम् भवमूलभङ्गाय मङ्गलं शिव शिवलिङ्गसङ्गाय मङ्गलम् भवमङ्गलाङ्गाय शिवसङ्गचूडाय भवमङ्गलाङ्गाय शिवसङ्गचूडाय कलितुङ्गसेन्याय मङ्गलं शिव विश्वेशपालाय मङ्गलं शिव विश्वेशपालाय मङ्गलम् काशीपुरेशाय मङ्गलं काशीदेशनाथाय मङ्गलं काशीनाथाय मङ्गलम् केशापहाराय पाशप्रमोदाय केशापहाराय पाशप्रमोदाय श्रीशादिमन्याय मङ्गलं शिव विश्वेशपालाय मङ्गलं शिव विश्वेशपालाय मङ्गलं शिव विश्वेशपालाय मङ्गलम् ॐ नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु लंबोदराय ॐ नमो व्रातपतये नमो गणपतये नमः प्रथमपतये नमस्ते अस्तु।